अथ षट्पञ्चाशः सर्गः। सा तथोक्ता तु वैदेही निर्भया शोककर्षिता तृणमन्तरतः कृत्वा रावणम् प्रत्यभाषत। राजा दशरथो नाम धर्मसेतुरिवाचलः सत्यसन्धः परिज्ञातो यस्य पुत्रः स राघवः। रामो नाम सधर्मात्मा त्रिषु लोकेषु विश्रुतः दीर्घबाहुर्विशालाक्षो दैवतम् सपतिर्मम। इक्ष्वाकूणाम् कुले जातः सिंहस्कन्धो महाद्युतिः लक्ष्मणेन सह भ्रात्रा यस्ते प्राणान् बधिष्यति। प्रत्यक्षम् यद्यहम् तस्य त्वया वै धर्षिता बलात् शयिता त्वम् हतः सङ्ख्ये जनस्थाने यथा खरः। यो एते राक्षसाः प्रोक्ता घोररूपा महाबलाः राघवे निर्विशाः सर्वे सुपर्णे पन्नगा यथा। तस्य ज्या विप्रमुक्तास्ते शराः काञ्चन भूषणाः शरीरम् विधमिष्यन्ति गङ्गाकूलमिमोर्मयः। तस्य ज्या विप्रमुक्तास्ते शराः काञ्चन भूषणाः शरीरम् विधमिष्यन्ति गङ्गाकूलमिमोर्मयः। असुरैर्वासुरैर्वा त्वम् यद्यवध्योऽसि रावण उत्पाद्य सुमहद्वैरम् जीवंस्तस्य न मोक्ष्यसे। सते जीवितशेषस्य राघवोऽन्तकरो बलि पशोर्यूपगतस्येव जीवितम् तव दुर्लभम्। यदि पश्येत् स रामस्त्वाम् रोषदीप्तेन चक्षुषा रक्षस्त्वमद्य निर्दग्धो यथा रुद्रेण मन्मथः। यश्चन्द्रम् नभसो भूमौ पातयेन्नाशयेतव सागरम् शोषयेद्वापि ससीताम् मोचयेदिह। गतासुस्त्वम् गतश्रीको गतसत्त्वो गतेन्द्रियः लङ्का वैधव्यसंयुक्ता त्वत्कृते न भविष्यति। न ते पापमिदम् कर्म सुखोदर्कम् भविष्यति याहम् नीता विना भावम् पतिपार्श्वात्त्वया बलात्। स हि देवरसंयुक्तो मम भर्ता महाद्युतिः निर्भयो वीर्यमाश्रित्य शून्ये वसति दण्डके। सते वीर्यम् बलम् दर्प मुत्सेकम् च तथाविधम् अपनेष्यति गात्रेभ्यः शरवर्षेण संयुगे। यदा विनाशो भूतानाम् दृश्यते कालचोदितः तदा कार्ये प्रमाद्यन्ति नराः कालवशम् गताः। माम् प्रधिष्यसते कालः प्राप्तोऽयम् राक्षसाधम आत्मनो राक्षसानाम् च बधायान्तः पुरस्य च। न शक्या यज्ञमध्यस्था वेदिः शृग्भाण्डमण्डित द्विजातिमन्त्रसम्पूता चण्डालेनाबमर्दितुम्। तथाहम् धर्मनित्यस्य धर्मपत्नी दृढव्रता त्वया स्पर्ष्टुम् न शक्याहम् राक्षसाधमपापिना। क्रीडन्ती राजहंसेन पद्मषण्डेषु नित्यशः हंसी सा तृणमध्यस्थम् कथम् द्रक्ष्येत मद्गुकम्।
इदं शरीरं निःसंज्ञं बन्धवाघातयस्वव नेदं शरीरं रक्ष्यं मे जीवितं वापि राक्षस न तु शक्यमपक्रोशं पृथिव्यां दातुमात्मनः एवमुक्त्वा तु वैदेही क्रोधात् सुपरुषं वचः रावणं जानकी तत्र पुनर्नोवाच किञ्चन सीताया वचनं श्रुत्वा परुषं रोमहर्षणम् प्रत्युवाच ततः सीतां भयसन्दर्शनं वचः शृणु मैथिलिमद्वाक्यं मासान् द्वादश भामिनी कालेनानेन नाभ्येषि यदि मां चारुहासिनि ततस्त्वां प्रातराशार्थं सूदाश्चेत्स्यन्ति लेशशः इत्युक्त्वा परुषं वाक्यं रावणः शत्रुरावणः राक्षसीश्च ततः क्रुद्ध इदं वचनमब्रवीत् शीघ्रमेव हि राक्षस्यो विरूपाघोरदर्शनाः दर्पमस्यापनेष्यन्तु मांसशोणितभोजनाः वचनादेवतास्तस्य सुघोराघोरदर्शनाः कृतप्राञ्जलयो भूत्वा मैथिलीं पर्यवारयन् वचनादेवतास्तस्य सुघोराघोरदर्शनाः कृतप्राञ्जलयो भूत्वा मैथिलीं पर्यवारयन् सताह प्रोवाच राजासौ रावणो घोरदर्शनाः प्रचल्य चरणोत्कर्षैर्दारयन्निव मेदिनीम् अशोकवनिका मध्ये मैथिली नीयतामिति तत्रेयं रक्षतां गूढं युष्माभिः परिवारिता तत्रैनां तर्जनैर्घोरैः पुनः सान्त्वैश्च मैथिलीम् आनयध्वं वशं सर्वा वन्यां गजवधूमिव इति प्रतिसमादिष्टा राक्षस्यो रावणेन ताः अशोकवनिकां जग्मुर्मैथिलीं परिगृह्यतु सर्वकामफलैर्वृक्षैर्नानापुष्पफलैर्वृताम् सर्वकालमदैश्चापि द्विजैः समुपसेविताम् सा तु शोकपरीताङ्गी मैथिलीजनकात्मजा राक्षसीवशमापन्ना व्याघ्रीणां हरिणी यथा शोकेन महताग्रस्ता मैथिलीजनकात्मजा न शर्म लभते भीरुः पाशवद्धा मृगी यथा न विन्दते तत्र तु शर्म मैथिली विरूपनेत्राभिरतीव तर्जिता पतिं स्मरन्ती दयितं च देवरं विचेतनाभूद्भयशोकपीडिता इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे षट्पञ्चाशः सर्गः